प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयाधोरुकां चारुप्रवालमणिभूषणाम् दण्डेन-मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम् प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयाधोरुकां चारुप्रवालमणिभूषणाम् दण्डेन-मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम् प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयाधोरुकां चारुप्रवालमणिभूषणाम् दण्डेन-मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम् प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयाधोरुकां चारुप्रवालमणिभूषणाम् दण्डेन-मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम् प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयाधोरुकां चारुप्रवालमणिभूषणाम् दण्डेन-मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम् प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयाधोरुकां चारुप्रवालमणिभूषणाम् दण्डेन-मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां
कठोरघनसत्कुचाम् प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयार्धोरुकां चारुप्रवालमणिभूषणाम् दण्डेन मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम् प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयार्धोरुकां चारुप्रवालमणिभूषणाम् दण्डेन मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम् प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयार्धोरुकां चारुप्रवालमणिभूषणाम् दण्डेन मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम् प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयार्धोरुकां चारुप्रवालमणिभूषणाम् दण्डेन मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम् प्रत्यग्रारुणसङ्काशपद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटितमुकुटश्रीविराजिताम् कौशीयार्धोरुकां चारुप्रवालमणिभूषणाम् दण्डेन मुसलेनापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमां नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम्